ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः यात इषुः शिवतमा शिवम् बभूव ते धनुः शिवा शरव्यायात बतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी गजानस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः या विशुङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् गुरुमाहि गुंसेः पुरुषम् जगत् शिवेन वचसा ता गिरिशाच्छावदावसि यथा नः सर्वमिज्जगदयक्ष्मगुम् सुमना असत् तद्यवोचरधिभक्ता प्रथमो दैव्योऽभिषक् अहेगिष्ठसर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुस्तु मङ्गलः ये चेवागुम् रुद्रा अभितो दिक्षुष्यताः सहस्रशो वैशागुम् हेड ईमहे असौ योपसर्पति नीलग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्तानो हन्तेभ्यो करम् नमः गमुम् च धन्वनस्त्वमुभयोराग्निजोर्ज्याम् यास्कते हस्त इषभः पदाता भगवो वप अवतत्यधनुस्त्वगुम् सहस्राक्षशते शुधे निषेर्यशल्यानाम् मुखा शिवो नः सुमना भव विद्यन्तनः कवर्तिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषवभाबुधस्य निषङ्गतिः याते हेतर्मेढुष्टमहस्ते बभूवते धनुः स यास्मानभिष्कतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नमो आगुभ्याम् तव धन्वने हरिते दन्दनो हेतिरस्तान् वृणक्तु विश्वतः अथो य इषुधिस्तपाले अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः यदा आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनम् वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यत